श्रीगुरुभ्यो नमः। हरिः ॐ। षट्त्रिंशस्तबकः। उन्नतस्तनस्थली विलोलहारमौक्तिकव्रातदीधिति प्रतानबद्धसौहृदा सदा अन्धकारि कामिनीदरस्मितद्युतिर्धुनोध्वन्धकारमन्तरङ्गवासिनं घनं मम अम्बरस्थले पुरा पुरन्दरो ददर्शया यां वदन्ति पर्वतप्रसूतिमैतिहासिकाः सा परा पुरामरेः पुरन्ध्रिकाखिलाम्बिका पुत्रकायमज्जते ददातु दक्षिणं करम् पादपङ्कजे धृता नरैरबाह्यभक्तिभिः पाणिपङ्कजे धृता नवेन्दुखण्डधारिणा चारुहेमहंसका मनोज्ञरत्नकङ्कणा लोकजालपालिनी पुनातु मां विलासिनी उक्षराजवाहनस्य जीविताद्गरीयसी पक्षिराजवाहनादिवर्ण्यमानवैभवा केकिलोकचक्रवर्तिवाहनेन पुत्रिणी वारणारि सार्वभौमवाहनागतिर्मम बालकुन्दकुड्मलालिकान्तदन्तपङ्क्तिका कुण्डलानुबिम्बशोभिशुद्धगण्डमण्डला बिभ्रतीरतीशवेत्र विभ्रमं भ्रुवोर्युगम् शुभ्रभानुशेखरस्य सुन्दरी प्रणम्यते। आलिदक्षवाहवैरियातु धानवाधितम् याररक्षदेववृन्दमिन्दिरादिवन्दिता सा कटाक्षपातधूतभक्तलोकपातका पावकाक्षसुन्दरी परात्परागतिर्मम तारकाधिनाथचूडचित्तरङ्गनर्तकी मन्दहाससुन्दरास्य पङ्कजानगात्मजा दीनपोषकृत्यनित्यबद्धबुद्धिरव्यया गृह्यते गणाधिपेन सर्वतो नृणापदे अष्टमी शशाङ्कखण्डदर्पभञ्जनालिका विष्टपत्रयाधिनाथमानसस्य डोलिका पापपुञ्जनाशकारिपादकञ्जधूलिका श्रेयसे ममास्तु शैललोकपालबालिका सानुमत्कुलाधिनाथ बालिकालिकुन्तला जङ्गमेव कापि तप्तहेमसालभञ्जिका भक्तियुक्तलोकशोकवारणाय दीक्षिता शीतशीतवीक्षिता लघुस्यतादघं मम पुण्यनाम संहतिः पुरारिचित्तमोहिनी पुष्पबाणचापचारुझिल्लिकाखिलाम्बिका पुण्यवैरिपुष्टदुष्टदैत्यवंशनाशिनी पुत्रकस्य रक्षणं पुरातनी करोतु मे क्षाममध्यमस्थली सुधाघटोपमस्तनी कृष्णसारलोचना कुमुद्वती प्रियानना भ्रूविलासधूतधैर्यकाञ्चनाद्रिकार्मुका काचिदिक्षुकार्मुकस्य जीविका जयत्युमा लोहिताचलेश्वरस्य लोचनत्रयीहिता। लोहितप्रभानिमज्जदब्जजाण्डकन्दरा। हासकान्तिवर्ध्यमानसारसारिमण्डला वासमत्र मे करोतु मानसे महेश्वरी। दक्षिणे क्षणप्रभाविजृम्भिताम्बुसम्भवा काममित्रवामनेत्रधाम तृप्तकैरवा। एकतः परः पुमान् परावराङ्गनान्यतः शुभ्रकीर्तिरेकमूर्तिरादधातु नः शिवम्। शुम्भदैत्यमारिणी सुपर्वहर्षकारिणी शम्भुचित्तहारिणी मुनीन्द्रचित्तचारिणी कामितार्थदायिनी करिप्रकाण्डगामिनी वीतकल्कमादधातु विघ्नराजमम्बिका। देवता सपत्नवंशकाननानलच्छटा वारणारि सार्वभौमवाहनाघनालका नन्दिवाहनस्य कापि नेत्रनन्दिनी सुधा नेत्रलाञ्छितालिका सुतं पुनातु कालिका। राजसुन्दराननामरालराजगामिनी राजमौलिवल्लभा मृगाधिराजमध्यमा राजमानविग्रहा विराजमानसद्गुणा राजते महीधरे मदम्बिका विराजते। पर्वचन्द्रमण्डलप्रभाविडम्बनानना पर्वताधिनाथ वंशपावनी सनातनी गर्वगन्धनाशिनी विभावरी विचारिणा शर्वचित्तनायिका करोतु मङ्गलं मम। ओजसश्च तेजसश्च जन्मभूमिरच्युता नीलकञ्जबन्धुबद्धमौलिरागमस्तुता वीतरागपाशजालनाशबद्धकङ्कणा विश्वपालिनी मया महेश्वरी विचिन्त्यते। अण्डमण्डलं यया निरन्तरं च पच्यते संस्फुरत्यशेषभूतहार्दपीठिकासुया श्वासदृष्टिसंविदुष्मनादवारिवर्त्मभिर्यामुपासते विदो नमामि तां परात्पराम्। पञ्चयुग्मवेषभृत्परात्परासुरार्चिता पञ्चवक्त्रवक्त्रपद्मचञ्चरीकलोकना वञ्चकान्तरङ्गशत्रुसञ्चयप्रणाशिनी प्रेतमञ्चशायिनी कुलं चिराय पातु मे। कर्मणा यथा विधिद्विजातयो यजन्ति यां ब्रह्मणा यथा श्रुतं स्तुवन्ति यामधीतिनः चेतसा यथा गुरुक्ति चिन्तयन्ति यां विदः सा परा जगत्त्रयी जनन्यजा जयत्युमा। वासुदेवजायया विनम्रया विषेविता वामदेव चाटुचित्रवाक्यबन्धलालिता वासवादिदेवता जयप्रणादहर्षिता वारयद्वघानि मे वसुन्धराभृतः सुता। पूर्णमासुधा मरीचिसुन्दरास्य मण्डला फुल्लपद्मपत्रदीर्घसम्प्रसन्नलोचना पुण्यभूनिषेवणाय पुत्रमेतमुद्यतम् पूर्णकाममादधातु पादलग्नमम्बिका। लालयन्ति बालकं वदं सशीतदीधितिं शीलयन्ति सूक्ष्मतां मनांसि योगिनामिव कालयन्तु पापिनां कुलानि संहति सतां पालयन्तु च स्मितानि योषितः पुरद्विषः पादसेविनः कवेर्मनोहरातिशक्वरी वर्ग एष नाट्यकारि निर्जरी गणो यथा लोकजालचक्रवर्ति पुण्ययोषितो मनः सम्मदाय साधु कष्टवारणाय कल्पताम्। हरिः ओम्।